वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य नवाह्निक महाभाष्ये अष्टमाह्निके अचः परस्मिन् पूर्वविधौ इति योगस्य प्रयोजनानि इति पाठ्यांशम् अध्यापयामि। अस्य पाठ्यांशस्य मुख्याः अंशाः भवन्ति। प्रथमः अंशः अस्य योगस्य पञ्च प्रयोजनानि उक्तानि। स्तोष्याम्यहं श्वो भूते इत्यादि रीत्या तत्र प्रयोजनानि उक्तानि वर्तन्ते। कानि प्रयोजनानि तत्र उक्तानि इत्युक्तौ पादिकम् औदवाहिं शातनीं पातनीं रावणिं धारिणीं स्रंस्यते ध्वंस्यते इति किल प्रयोजनानि उक्तानि। तत्र पादिकः पात् शब्दस्य पदादेशः प्राप्नोति। पादशब्दान्त्यस्य अकारस्य लोपः कृतः, तस्य स्थानिवत्वेन पदादेशः वार्यते। एवं औदवाहिः तत्र ऊठ् प्राप्नोति, वाहवूठ्। एवं शातनीं पातनीम् इत्यादौ अल्लोपः, स्रंस्यते इत्यादौ किं प्राप्नोति? अनिदिताम् इति सूत्रेण अनुनासिकलोपः प्राप्नोति इति पञ्चप्रयोजनानि उक्तानि। स्थानिवत्वेन तत्र अनुनासिकलोपः वारितः। एवं प्रयोजनेषु उक्तेषु तेषाम् अन्यथा सिद्धत्वेन तानि प्रयोजनानि प्रत्याख्यातानि। द्वितीयः अंशः अन्यत् प्रयोजनमुक्तं याज्यते वाप्यते इति। यजधातोः निजन्तात् कर्मणि यक्। तत्र वचिस्वपि यजादीनां किति सम्प्रसारणं प्राप्नोति। निलोपस्य स्थानिवत्वेन तेन व्यवधानात् सम्प्रसारणं वार्यते इति प्रयोजनमुक्तं। तदपि प्रयोजनं निराकृतं। ततः पट्व्या मृद्व्या इति मूर्धाभिषिक्तं प्रयोजनमुक्तं। पटु ई आ परयणादेशः, तस्य स्थानिवत्वेन पूर्वयणादेशः। तदानीं तदपि प्रयोजनम् असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषया साधितं वर्तते। अतः एतदपि प्रयोजनं निराकृतम्। अन्यः चतुर्थः अंशः असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषा अवश्यं कार्या, बहुप्रयोजनवती एषा परिभाषा वर्तते। अतः तया परिभाषया पट्व्या इत्यादीनां प्रयोजनानां सिद्धत्वेन पट्व्या इत्यादिकम् अस्य सूत्रस्य प्रयोजनं भवितुं नार्हति इति तदपि प्रत्याख्यातम्। पञ्चमः अंशः अस्मिन् विषये, नाम पट्व्या मृद्व्या सूत्रस्य प्रयोजनं वा परिभाषायाः प्रयोजनं वा इति विषये प्रत्याख्यानवादि प्रयोजनवादिनोः मध्ये महान् विचारः प्रवृत्तः। षष्ठः अंशः
अस्य सूत्रारंभस्य प्रयोजनानि उक्तानि। ततः अन्तिमः अंशः अस्य अतिदेशस्य आरंभे वैयाकरणः इत्यादौ दोषः प्रवर्तते इति शंका कृता। तस्य अनादिष्टादचः इति अचः अनादिष्टात् इति विशेषणं दत्वा सोऽपि दोषः परिहृतः। एते अस्य पाठ्यांशस्य मुख्याः अंशाः भवन्ति। उपोद्घातः अस्य योगस्य नाम अचः परस्मिन् पूर्वविधौ इति योगस्य प्रयोजनानि उक्तानि स्तोष्याम्यहम् इत्यादिरीत्या भाष्यवचनं वर्तते। तस्य कोवार्थः हे श्वोभूते, श्वोभूतिः नाम कश्चन शिष्यः, तस्य नाम श्वोभूतिः इति। हे श्वोभूते एवं हे नेतारौ, नेतारौ नाम शिष्यौ, योगस्यास्य प्रयोजनानि स्तोष्यामि नाम कथयामि। पादिकम् औदवाहिं शातनीं पातनीं धारणीं रावणीं स्रंस्यते ध्वंस्यते इति पंच प्रयोजनानि उक्तानि। अत्र पादिकम् इत्यत्र पाद् अंत्यस्य लोपानन्तरं पादः पत् अनेन सूत्रेण पदादेशः प्राप्नोति। अल्लोपस्य स्थानिवत्वेन पदादेशः वार्यते। औदवाहिः उदवाहस्य अपत्यम् अतयिञ् आदिवृद्धिः औदवाहायि यस्येति च अकारलोपः। अकारलोपे अत्र औदवाहिः इत्यत्र किं प्राप्नोति? वाहवूट्, ऊट् प्राप्नोति। अल्लोपस्य स्थानिवत्वेन अयमपि दोषः वारितः। शातनीं पातनीं धारणीं रावणीं अत्र टिलोपः एवं अल्लोपो नः अल्लोपः। शातनीम् इत्यत्र अल्लोपो नः, धारणीम् इत्यत्र टिलोपः। स्रंस्यते ध्वंस्यते इत्यत्र अनुनासिकलोपः। एवं पदादेशादयः प्राप्नुवन्ति। अतः स्थानिवत्वेन एते आदेशाः परिह्रियन्ते इति स्थानिवद्भावस्य एतानि प्रयोजनानि उक्तानि। तदानीम् उच्यते नैतत् प्रयोजनम्, एतानि अस्य योगस्य प्रयोजनं न भवति, प्रयोजनानि भवितुं नार्हन्ति। अर्थात् अन्यथा सिद्धत्वात् इति। असिद्धपदत्राभात् टिलोपादीनां प्राप्तौ सत्याम् अल्लोपादीनाम् असिद्धत्वं वर्तते। अतः अत्र पदादेशादीनां प्राप्तिः नास्ति इति। अन्यः अंशः अन्यत् प्रयोजनमुक्तं याज्यते वाप्यते इति। यजधातोः निजन्तात् कर्मणि यक् निलोपः याज्यते। अत्र
वचिस्वपि यजादीनां किति अनेन सूत्रेण संप्रसारणं प्राप्नोति। निलोपस्य स्थानिवत्वेन संप्रसारणं परिहृतं। ततः अन्यत् प्रयोजनमुक्तं पट्व्या मृद्व्या पदस्य विभज्यान्वाख्यानपक्षे पटु ई आ एवं स्थिते परयणादेशः कृतः। पटु य आ यनादेशस्य स्थानिवत्वेन अच्परत्वात् पूर्वयनादेशः पट्व्या मृद्व्या इति सूत्रप्रयोजनवादिना एतत् प्रयोजनं प्रदर्शितम्। प्रत्याख्यानवादी वदति असिद्धं बहिरंगमंतरंगे अंतरंगे कार्ये कर्तव्ये बहिरंगस्य असिद्धत्वात् अनया परिभाषयैव पट्व्या इत्यादीनां सिद्धत्वेन एतत् अस्य योगस्य प्रयोजनं न भवति इति। अन्यः अंशः वैयाकरणः सौवश्वः इत्यादौ दोषः प्रदर्शितः, सोऽपि दोषः वारितः। तत्र अनादिष्टादचः पूर्वस्य विधौ कर्तव्ये इति अचः अनादिष्टात् इति विशेषणं देयम् इति विचारः कृतः। एवं रीत्या बहवः अंशाः अस्मिन् पाठ्यांशे विचारिताः। अचः परस्मिन् पूर्वविधौ अयं योगः कुतः आरब्धः? स्थानिवदादेशो नल्विधौ इति वर्तते किल इत्युक्तौ अल्विद्यर्थमिदं परनिमित्तः अजादेशः स्थानिवत् स्यात् कदा पूर्वस्य विधौ कर्तव्ये इति। अस्य योगस्य कानि प्रयोजनानि इति चिन्तायां तत्र प्रतिपाद्यते। भाष्ये किमुक्तं? स्तोष्याम्यहं पादिकम् औदवाहिं ततः श्वोभूते। श्वोभूतिः नाम कश्चन शिष्यः। हे श्वोभूते अहं स्तोष्यामि, अहं कथयामि। ततः नेतारौ आगच्छतं, नेतारौ नाम शिष्यौ आगच्छतं अहं कथयामि। पादिकः औदवाहिः शातनी पातनी एतादृशानि प्रयोजनानि अस्य योगस्य वर्तन्ते इति। पादिकः पद्भ्यां चरति, ठक् प्रत्ययः, ठस्य इकादेशः, पाद शब्दान्त्यस्य लोपः, यस्येति च भस्य इवर्णावर्णयोः लोपः स्यात् ईकारे तद्धिते च परि। तद्धित प्रत्ययः परत्वेन वर्तते, अतः पादिकः पाद इक लोपः कृतः, पात् शब्दः वर्तते, तदानीं पादः पत् भसंज्ञायां पदादेशः प्राप्नोति। औदवाहिः उदवाहस्य अपत्यम् अतय् औदवाहिः। अत्र औदवाह इ यस्येति च अकारलोपः। तर्हि वाहवूट् वूट् प्राप्नोति। उभयत्र अल्लोपस्य स्थानिवत्वेन पदादेशः न भवति। औदवाहिः इत्यत्र वूट् अपि न भवति। शातनी पातनी, शातन पातन, तत्र ल्युडन्तात् ङीप् प्रत्ययः। शातन इ यस्येति च शातनी पातनी, शातन् इ अल्लोपो नः। अंगावयव
असर्वनामस्थान यजादि स्वादि परः यः अन् तस्य अकारस्य लोपः प्राप्नोति अत्र। स्थानिवत्वे तेन व्यवधानात् अल्लोपस्य आपत्तिः नास्ति। धारणिः रावणिः धारणिः रावणिः धारणस्य अपत्यं यञ् प्रत्ययः धारणि धारणा इ अल्लोपः। अत्र धारन् इ नस्तद्धिते इति सूत्रेण टिलोपः प्राप्नोति। अल्लोपस्य स्थानिवत्वेन टिलोपः वारितः। स्रंस्यते स्रंस् धातोः निजन्तात् कर्मणि यक् निलोपः। अनिदितां हल उपधायाः किङिति नलोपः प्राप्नोति। प्राप्तौ निलोपस्य स्थानिवत्वेन नलोपस्य उपधात्वाभावेन आपत्तिः नास्ति इति एतानि प्रयोजनानि अस्य योगस्य प्रदर्शितानि। एतानि निरस्तानि ततः असिद्धपदत्राभात् इति सूत्रं वर्तते। समानाश्रये तस्मिन् कर्तव्ये तत् असिद्धं भवति इति। बाधिकारम् अभिव्याप्य इदम् अनुवर्तते अधिक्रियते इति। श्नान्नलोपः एतदारभ्य आपाद समाप्तेः विहितं यद्यत् कार्यं वर्तते तत् आभीयं भवति। आभीये तस्मिन् कर्तव्ये तदसिद्धम्। प्रकृते समाननिमित्तकत्वं यत्र नाम यस्य कार्यस्य असिद्धत्वम् अपेक्ष्यते तस्य यत् निमित्तं वर्तते तन्निमित्तकं यत् अन्यत् कार्यं तस्मिन् कर्तव्ये एतत् कार्यम् आभीयम् असिद्धं भवति। इदानीं पदादेशादिदृष्ट्या अल्लोपादीनाम् असिद्धत्वेन अत्र पदादेशादयः न प्राप्नुवन्ति इति एतत् प्रयोजनं निरस्तं वर्तते। अन्यत् प्रयोजनं प्रदर्श्यते। याज्यते वाप्यते यजधातोः निच् प्रत्ययः निजन्तात् कर्मणि यक् निलोपः याज्यते याज्यते याज् अत्र वचिस्वपि यजादीनां किति अनेन सूत्रेण संप्रसारणं प्राप्नोति। संप्रसारणे प्राप्ते अचः परस्मिन् पूर्वविधौ अनेन सूत्रेण निलोपस्य स्थानिवत्वात् तेन व्यवधानेन संप्रसारणापत्तिः नास्ति इति वारितम्। ततः एतत् प्रयोजनं प्रत्याख्यातम्। कथं प्रत्याख्यातं? यजादेः विहितः यः कित् वर्तते। प्रकृते याज् याजि इत्यस्मात् कित् विहितः। यजादेः कित् न विहितः। अतः अत्र संप्रसारणस्य प्रवृत्तिरेव नास्ति। यदि प्रवृत्तिः नास्ति तर्हि दोषवारणं किमर्थम्? अतः एतदपि अस्य योगस्य प्रयोजनं न भवति। अन्यत् प्रयोजनम् उच्यते अस्य सूत्रस्य पट्व्या मृद्व्या इति। पट्व्या नाम पदस्य विभज्यान्वाख्यानपक्षः। पदनिष्पादने यावन्तः प्रत्ययाः यावन्ति कार्याणि तानि सर्वाणि एकवारमेव नाम यदा रामेभ्यः अथवा अन्यदुदाहरणं पश्यामः। पट्वी पटुशब्दः तत्र ङेष्प्रत्ययः अपेक्ष्यते, तृतीया विभक्तिः अपेक्ष्यते। सर्वमपि प्रातिपदिकात् एकवारमेव। अयं पक्षः
पदस्य विभज्यान्वाख्यानपक्षः। नो चेत् पट्वी शब्दस्य निष्पत्तिः ततः तृतीया विभक्ति एकवचनम् अयम् अन्यः पक्षः। पदस्य विभज्यान्वाख्यानपक्षे पदावधिक अन्वाख्यानं पटु बोतो गुणवचनात् ङीष् प्रत्ययः ततः तृतीया विभक्तौ एकवचने टा प्रत्ययः पटु ई आ एवं स्थिते तत्र परयणादेशः नाम अत्र उभयोः यणादेशः प्राप्नोति। पटु इत्यत्र उकारस्य यणादेशः प्राप्नोति ईकारं निमित्तीकृत्य आकारं निमित्तीकृत्य ईकारस्यापि यणादेशः प्राप्नोति। कृताकृत प्रसंगित्वं नित्यत्वं कृताकृत प्रसंगित्वेन नित्यत्वं पूर्वयनादेशे कृते अकृतेपि परयणादेशः प्रवर्तते अतः नित्यत्वात् परयणादेशः। पटु य आ एवं स्थिते यकारस्य नाम यणादेशस्य स्थानिवत्वेन अच्परत्वात् पूर्वयणादेशे पट्व्या इति रूपं सिद्ध्यति। इति पट्व्या मृद्व्या इति अस्य योगस्य मूर्धाभिषिक्तम् उदाहरणम् इति सूत्रप्रयोजनवादिना उक्तम्। एवं स्थिते प्रत्याख्यानवादी प्रकारान्तरेण अनयोः उदाहरणयोः सिद्धत्वेन पट्व्या इत्यादिकम् अस्य योगस्य प्रयोजनं भवितुं नार्हति इत्युक्तम्। कथं सिद्ध्यति इत्युक्तौ असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषा। वाहवूट् इति सूत्रेण इयं परिभाषा ज्ञाप्यते। ऊट् ग्रहणेन इयं परिभाषा ज्ञाप्यते। अस्याः परिभाषायाः बहूनि प्रयोजनानि वर्तन्ते। अंतरंगे कार्ये कर्तव्ये जातस्य समकालप्राप्तस्य च बहिरंगस्य असिद्धत्वम् इति। प्रकृते पटु ई आ पूर्वोपस्थितनिमित्तकत्वेन पूर्वयनादेशस्य अंतरंगत्वम्। अंतरंगे कार्ये कर्तव्ये परयणादेशस्य असिद्धत्वात् प्रथमतः पूर्वयणादेशः भवति ततः परयणादेशः। अतः पट्व्या इति रूपस्य सिद्धत्वेन पट्व्या इत्यादि रूप संपादनाय स्थानिवत्वस्य आवश्यकता नास्ति। अतः एतत् अस्य योगस्य न प्रयोजनम् इति प्रत्याख्यानवादिना इदं प्रयोजनं निराकृतम्। प्रत्याख्यानवादिना नाम सूत्रस्य यत् प्रयोजनमुक्तं तत् प्रयोजनं परिभाषया सिद्ध्यति इति किल प्रत्याख्यानवादिना उक्तं। सः स्वकीयं मतं समर्थयति। एषा परिभाषा अवश्यं वक्तव्या असिद्धं बहिरङ्गमन्तरङ्गे इति। किमर्थं वक्तव्यम् इत्युक्तौ एकम् उदाहरणं स्वरप्रक्रियायां स्वरसम्पादनाय कर्त्र्या हर्त्र्या इति स्वीकुर्मः। कर्तृशब्दः तृतीया विभक्तिः टा प्रत्ययः कर्तृ टा इति वर्तते। कर्तृ धातुस्वरेण उदात्तः भवति। टा प्रत्ययः अनुदात्तः भवति। कर्तृ
आ एवं वर्तते। इदानीं सूत्रप्रयोजनवादिना किमुक्तं? प्रथमतः परयणादेशः इति किल उक्तं। कर्तृ अत्र कर्तृ आ मध्ये ङी प्रत्ययः एकः वर्तते, कर्त्र्या इति रूपम्। अतः कर्तृशब्दात् ऋण्येभ्यो ङीप् इति ङी प्रत्ययः। पुंसि कर्तृ आ कर्त्रा। इदानीं कर्त्र्या कर्तृशब्दात् स्त्रियां ऋण्येभ्यो ङीप्। कर्तृ ई टा प्रत्ययः पदस्य विभज्यान्वाख्यानपक्षे कर्तृ ई अ। सूत्रप्रयोजनवादिना किमुक्तं? प्रथमतः परयणादेशः भवति इत्युक्तं। कर्तृ ई आ ईकारस्य यणादेशः कृतः। कर्तृ य आ अत्र इष्टः स्वरः न सिद्ध्येत्। पूर्वयणादेशः कृतः कर्त्र्या इति रूपं सिद्ध्यति, परन्तु इष्टः स्वरः न सिद्ध्येत्। कः स्वरः? उदात्तयनो हल् पूर्वात् इति। उदात्तस्य स्थाने यः यन् वर्तते हल् पूर्वः भवति, ततः परा शशादिः विभक्तिः उदात्ता भवति इति। इदानीं सूत्रप्रयोजनवादिना किमुक्तं? परयणादेशः इति। यदि परयणादेशः, परस्य नाम कस्य यणादेशः? ईकारस्य यणादेशः। कर्तृ ई आ ईकारस्य यणादेशः। नाम उदात्तस्य स्थाने यण् न भवति, कर्तृ अयम् उदात्तः भवति, ताप् प्रत्ययः अनुदात्तः। अतः उदात्तयन्त्वाभावेन अत्र ताप् प्रत्ययस्य उदात्तत्वं न सिद्ध्येत्। एतादृश प्रयोजन संपादनाय अर्थात् स्थानिवत्वेन एतादृशं न सिद्ध्यति, तत्संपादनाय अंतरंगपरिभाषा अवश्यम् आश्रयणीया। यदा परिभाषा आश्रीयते तदानीम् अंतरंगे कर्तव्ये बहिरंगस्य असिद्धत्वात् प्रथमतः पूर्वयणादेशः नाम ऋकारस्य रेफः अर्थात् उदात्त यन् भवति। एवञ्च यदा उदात्त यन् भवति ततः परस्य ईकारस्य उदात्तत्वं पुनः तस्य यणादेशः पुनः उदात्त यन् भवति, ततः परस्य आकारस्य उदात्तत्वम् इष्टं सिद्ध्यति इति परिभाषावादिना उक्तं। तदानीं सूत्र प्रयोजनवादी वदति अनेनापि सिद्धः स्वरः नाम स्थानिवत्वेनापि नाम स्थानिवद्भावेन स्थानिवत्वस्य इदं प्रयोजनम् इत्युक्तावपि कर्त्र्या परयणादेशे कृतेपि स्वरः सिद्ध्यति। कथं सिद्ध्यति इत्युक्तौ आरभ्यमाणे नित्यः असौ इति। यथा परयणादेशस्य नित्यत्वम् एवं पूर्वयणादेशस्यापि नित्यत्वम्। कथं? परयणादेशः कृतः स्थानिवत्वेन पूर्वयणादेशोऽपि प्राप्नोति, अर्थात् कृते अकृतेऽपि प्राप्नोति पूर्वयणादेशः। अतः पूर्वयणादेशः नित्यः। नित्यत्वात् पूर्वयणादेशः
कर्तृ ई आ एवञ्च स्वरः सिद्ध्यति उदात्तयन् भवति इति सूत्रप्रयोजनवादिना प्रयोजनं सम्पादितम्। इदानीं प्रत्याख्यानवादी कथयति भवतु स्थानिवत्वेन परयणादेशः कृतः परयणादेशस्य स्थानिवत्वेन पूर्वयणादेशोऽपि प्राप्नोति अतः कृते अकृतेऽपि पूर्वयणादेशः इत्युक्तम्। अर्थात् पूर्वयणादेशस्यापि नित्यत्वं साधितं परयणादेशस्यापि नित्यत्वम् अतः परयणादेशोऽपि नित्यः पूर्वयणादेशोऽपि भवदुक्तरीत्या नित्यः। तर्हि उभयोरपि नित्यत्वे तर्हि कः भवति? व्यवस्थया चासौ परः भवति विप्रतिषेधे परं कार्यम् इति किल। असंभवोऽपि विप्रतिषेध बीजम्। प्रकृते कर्तृ ई आ अत्र द्वयोः यणादेशयोः युगपत् असंभवः अतः असंभवोऽपि विप्रतिषेधस्य बीजं भवति। प्रकृते व्यवस्थया परयणादेशः कर्तृ ईकारस्य तर्हि दोषः तदवस्थयेव। एवञ्च किं वक्तव्यम्? अन्तरङ्गपरिभाषया स्वरः अन्तरङ्गपरिभाषया तत्र पूर्वयणादेशः सम्पादनीयः उदात्तत्वस्वरः तदानीमेव सिद्ध्यति इत्युक्तं केन? प्रत्याख्यानवादिना। पुनः सूत्रप्रयोजनवादी कथयति एवं तर्हि योऽत्र उदात्तयन् तदाश्रयः स्वरः भविष्यति। भवतु परयणादेशः अनन्तरं पूर्वयणादेशः कृतः। पूर्वयणादेशः ऋकारस्य स्थाने रेफः ऋकारः उदात्तः रेफः उदात्तस्य स्थाने यण् भवति ततः परस्य टाप्रत्ययस्य उदात्तत्वं सिद्ध्यति किल इति सूत्रप्रयोजनवादिना उक्ते प्रत्याख्यानवादी कथयति यकारेण व्यवधानं वर्तते परयणादेशः यकारः तेन व्यवधानं वर्तते इति आक्षेपे कृते प्रयोजनवादी कथयति स्वरविधौ व्यञ्जनमविद्यमानवत् स्वरविधौ व्यञ्जनम् अविद्यमानवत् अतः अविद्यमानवद्भावेन उदात्तयनः परत्वेन टाप्रत्ययस्य उदात्तत्वं सिद्ध्यति इति प्रयोजनवादिना कथिते। परिभाषावादी कथयति भवता येन प्रकारेण उदात्तत्वं साधितं प्रकारान्तरेण मया उदात्तत्वं साध्यते। कथं साध्यते? असिद्धं बहिरङ्गमन्तरङ्गे इति। अत्र पक्षद्वयम् आगतम्। सूत्रप्रयोजनवादिनः एकः पक्षः प्रत्याख्यानवादिनः अपरः पक्षः। सूत्रप्रयोजनवादिनः पक्षे स्वरविधौ व्यञ्जनम् अविद्यमानवत् इति परिभाषा अङ्गीकार्या। प्रत्याख्यानवादिनः पक्षे असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषा अङ्गीकार्या। अनयोः पक्षयोः कः पक्षः श्रेष्ठः इति शङ्का जायते। तस्य समाधानमुच्यते असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषा अवश्यं स्वीकार्या बहुप्रयोजनवती एषा परिभाषा भवति इति। असिद्धं बहिरङ्गमन्तरङ्गे इति
परिभाषायाः बहूनि प्रयोजनानि सन्ति। अतः न हि एकं प्रयोजनम् अन्यानि प्रयोजनानि वर्तन्ते। अतः असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः आवश्यकत्वेन पट्व्या इत्यादौ तेनैव न्यायेन अन्तरङ्गन्यायेन प्रयोजनं सिद्ध्यति। अतः सूत्रस्य इदं प्रयोजनं मास्तु इति। इयं परिभाषा नाम असिद्धं बहिरङ्गमन्तरङ्गे वाहवूट् इति वूट् ग्रहणेन ज्ञाप्यते। एवं लोकन्यायसिद्धापि इयं परिभाषा। तत्र भाष्ये किमुक्तं? प्रत्यङ्गवर्ती लोकः लक्ष्यते इति। मनुष्यः प्रातरुत्थाय प्रथमतः किं करोति? स्वसम्बन्धीनि कार्याणि करोति। स्वसम्बन्धि कार्यं परित्यज्य अन्येषां कार्यं न करोति। तादृशं लोके कुत्रापि न दृश्यते। अतः स्वसम्बन्धि कार्यं करोति, ततः सुहृदां, ततः सम्बन्धिनाम्। एवमेव प्रकृते अन्तरङ्गपरिभाषायाः बहुप्रयोजनवत्वेन अवश्यम् एषा परिभाषा स्वीकार्या। अत्र अन्योपि विशेषः वर्तते। यथा कश्चन क्रमः अत्र आश्रीयते, प्रत्यङ्गवर्ती लोकः लक्ष्यते, तद्वत् प्रातिपदिकार्थविषयेपि कश्चन क्रमः वर्तते। स्वार्थ द्रव्य लिंग संख्या कारक। विशिष्टबुद्धिं प्रति विशेषणज्ञानस्य कारणत्वेन प्रथमतः स्वार्थबुद्धिः ज्ञायते। तदनन्तरं धर्मस्य आश्रयः पदार्थः भवति, द्रव्यं भवति। अतएव तदनन्तरं स्वार्थद्रव्य द्रव्यबुद्धिः, द्रव्यविषयकं ज्ञानं, स्वार्थ द्रव्य लिंगं, लिंगं संख्या च द्रव्यम् आश्रित्य वर्तेते। अतः लिंगबोधः, तदनन्तरं संख्याबोधः, तदनन्तरं बहिर्भूतकारकेण सम्बन्धः, कारकसम्बन्धः। यया आनुपूर्व्या अत्र बुद्धिः जायते, तेनैव क्रमेण तत्प्रयुक्तकार्याण्यपि प्रवर्तन्ते। एवञ्च पटु ई आ, पटु ई आ इत्युक्तौ प्रथमतः स्वार्थः, तदनन्तरं द्रव्यं, तदनन्तरं लिंगम् इति क्रमः वर्तते। तत्तत् कार्याण्यपि तेनैव क्रमेण प्रवर्तन्ते। अतः प्रथमतः उकारस्य यणादेशः प्रवर्तते, नाम पूर्वयणादेशः। एवञ्च पट्व्या इत्यादिकं न सूत्रारम्भस्य प्रयोजनम् इति प्रयोजनवादिना यत् प्रयोजनमुक्तं तत् प्रयोजनं प्रत्याख्यानवादिना प्रत्याख्यातं वर्तते। इदानीं प्रयोजनवादी सूत्रारम्भस्य अन्यानि प्रयोजनानि कथयति। पठयति, लघयति, पटु, पटुमाचष्टे, पटु शब्दात् प्रातिपदिकात् तत्करोति तदा चष्टे। अनेन सूत्रेण निच् प्रत्ययः पटु इ प्रातिपदिकात् धात्वर्धे बहुलमिष्टवच्च नाविष्टवत्। निच् प्रत्यये परे इष्टवद्भावः, इष्टवद्भावेन टिलोपः। टेः लोपे पटि
ततः लटि प्रथमपुरुषैकवचने पठयति। इदानीं पठ इ अत उपधायाः उपधावृत्तिः प्राप्नोति। टिलोपस्य स्थानिवत्वेन उपधावृत्तिः वार्यते इति। अवधीत् इति हनधातोः लुङ् प्रथमपुरुषैकवचनं, लुङि च हनधातोः वधादेशः वध, चिलिप्रत्ययः सिजादेशः इडागमः ईडागमः अवध इस् ईत्। एवं स्थिते अतो लोपः अवध ईत्। इदानीम् अतो हलादेर्लघोः अनेन सूत्रेण वृद्धिः प्राप्नोति। अत्र अल्लोपस्य स्थानिवत्वेन वृद्धिः वार्यते। बहुखट्वकः बह्व्यः खट्वाः यस्मिन् सः बहुखट्वा ह्रस्वः कृतः बहुखट्वकः। एवं स्थिते ह्रस्वान्ते अन्त्यात् पूर्वं ह्रस्वान्ते बहुखट्व इति ह्रस्वान्तः भवति। अतः स्वरः तत्र प्राप्नोति, उदात्तत्वं प्राप्नोति इति शङ्कायां स्थानिवद्भावेन ह्रस्वान्तत्वाभावात् तत्र स्वरापत्तिः नास्ति। स्थानिवद्भावस्वीकारे अनिष्टम् अत्र शङ्क्यते। वैयाकरणः सौवश्वः, वैयाकरणः वि आङ्पूर्वक क्रीधातोः व्याक्रियन्ते शब्दाः अनेन करणार्थे ल्युट् प्रत्ययः। व्याकरणं व्याकरणमधीते तदधीते तद्वेद, व्याकरणशब्दात् अन् प्रत्ययः। व्याकरण अ नैवाभ्यां पदान्ताभ्यां पूर्वौ तु ताभ्याम् ऐच्, यकारात् पूर्वम् ऐजागमः। वैयाकरणः अत्र वैयाकरणः वै ऐकारः वर्तते किल, यकारः वि आङ्, वि इत्यत्र इकारस्य स्थाने यकारः कृतः। तस्य स्थानिवद्भावेन अच्परत्वात् आयादेशः प्राप्नोति। एवं सौवश्वः सुष्ठु अश्वः स्वश्वः, ततः भवार्थे अन् प्रत्ययः स्वश्व, ऐजागमे औकारः भवति। वकारात् पूर्वम् औकारः सौवश्वः। अत्रापि उकारस्य स्थाने यनादेशेन बकारः आगतः, तस्य स्थानिवद्भावेन अच्परत्वात् औकारस्य आवादेशः प्राप्नोति। आवादेशे आवादेशः। वैयाकरणः इत्यत्र आयादेशापत्तिः दोषः, सौवश्वः इत्यत्र आवादेशापत्तिः दोषः। एवं रीत्या अनिष्टम् आशङ्कितं वर्तते। तस्याः परिहारः उच्यते। किमिति? अचः पूर्वविज्ञानात् ऐचोः सिद्धम् इति। अचः पूर्वविज्ञानात् ऐचोः सिद्धम्। अनादिष्टादचः पूर्वस्य विधौ कर्तव्ये स्थानिवद्भावः पूर्वस्य विधौ स्थानिवत्। अचः कस्मात् पूर्वस्य? अचः, अचः इत्यस्य विशेषणम्
अनादिष्टात् अनादिष्टादचः पूर्वः यः वर्तते तस्य विधौ कर्तव्ये तस्य विधौ स्थानिवद्भावः प्रकृते कथं वर्तते व्याकरण अन्प्रत्ययः व्याकरण ऐजागमः आदिष्टादचः पूर्वः ऐकारः अनादिष्टादचः पूर्वः न भवति अर्थात् आदेश अनन्तरम् ऐकारः आगतः नैवाभ्यां पदान्ताभ्याम् इति सूत्रेण अतः यत्र अनादिष्टादचः पूर्वस्य कार्यं क्रियते तत्रैव स्थानिवद्भावः प्रकृते वैयाकरणः इत्यत्र सौवश्वः इत्यत्र च दोषः नास्ति अयमर्थः कथं लभ्यते अनादिष्टादचः पूर्वस्य विधौ कर्तव्ये सूत्रे नास्ति इत्युक्तौ अचः परस्मिन् पूर्वविधौ अचः इति आदेशेन अन्वेति तत् षष्ठ्यन्तम् अचः स्थाने आदेशः परन्तु अचः इति आवृत्य पञ्चम्यन्तमपि स्वीकर्तुं शक्यते तत्र यदि पञ्चम्यन्तं तर्हि केन सूत्रेण पञ्चमी कार्या अन्यारादितरर्थेदिकञ्चूत्तरपदाजाहि युक्ते अन्य आरादि शब्दैः योगे पंचमी विभक्ति विधीयते प्रकृते अचः इति पंचमी इत्युक्तं दिग्वाचकः शब्दः तत्र अध्याहर्तव्यः कः इत्युक्तौ अचः पूर्वशब्दः तत्र अध्याह्रियते अचः पूर्वः इति पूर्वस्य विधौ इति वर्तते कस्मात् पूर्वस्य इति आकांक्षा जायते आदेशात् पूर्वस्य विधौ कर्तव्ये इति अनादिष्टादिति नास्ति अचः अनादिष्टात् इति विशेषणम् अपूर्वतया देयं वर्तते एवञ्च अनादिष्टात् अचः पूर्वस्य विधिं प्रति स्थानिवद् भवति इत्यर्थः तत्र लभ्यते अचः इत्यत्र एकं षष्ठ्यन्तम् अपरं पञ्चम्यन्तम् एवं अचः स्थाने अचः पूर्वस्य कीदृश अचः पूर्वस्य अनादिष्टादचः पूर्वस्य विधिं प्रति कस्मात् पूर्वस्य आदेशात् पूर्वस्य इति एवञ्च अनादिष्टादचः पूर्वस्य विधौ कर्तव्ये परनिमित्तः आदेशः स्थानिवद् भवति इत्युक्तत्वेन प्रकृते वैयाकरणः सौवश्वः इत्यादौ दोषः स्थानिवत्वस्य प्रसक्तिः नास्ति इति।